आप्नोदिन्द्रो भोजतीस्तस्मादावपो अरस्थन अपकामग्रस्यन्दमाना अवीवरतमोहिकम् इन्द्रो पश्यक्तिभिर्देवीस्तस्माद्वार्नामबोहितम् एको देवो अप्यतिष्ठत्स्यन्दमानागथापशम् उदारिषर्महीरिति तस्मादुदकमुच्यते आपो भद्रा घृतविदाप आसुरग्नीशोभौ बिभ्रत्यापयित्ताः तीव्रो रसो मधुपृचा परङ्गम आमा प्राणेन सह वर्चसागन् आदित्वस्याम् जितवा शृणोम्यामाघोषो गच्छति नाम्न आसाम् मन्ये भेजानो अमृतस्य तर्हि हिरण्यवर्णा आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणागचक्षसे योमशिवतमोरसस्तस्य भाजगते हनः तस्मा अरङ्गमामवो यस्य क्षगागजिन्वथ आपो जनगथाजनः दिविश्रगस्वान्तरिक्षे गतस्व पृथिव्या सम्भव ब्रह्मवर्चसमसि गृह्णात्येतद्वापराजसूयङ्गिदेते ग्रहाः सवो अग्निर्वर्णसवो ताभ्यामेव सूयतेऽथो उभावेव लोकावभिजगति कश्च राजसूये देजानस्य आपो भवन्त्यापो वा अग्नेर्भ्रातृव्यागदपो अघोरर्षिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निकृतुचरमायामिष्टकायां शतरुद्रीगजपे अभिषेचने विनियोगः सकलस्कृद्राध्यागस्कि श्रीरुद्रो देवता एकागागत्री छन्दः तिस्रोऽनुष्टुभः सप्तानुष्टुभः द्वे जगत्यौ वचने विनियोगः अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्टोमात्मने करिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषट् निरूढपशुबन्धात्मने कवचाजहुं ज्योतिष्ठोमात्मने नेत्रत्रिकाय वषट् सर्वकृत्वात्मने अस्त्राय फट् भूर्भुवस्वरोम् ध्यानम् आपाताडनभस्थलान्तभुवनब्रह्माण्डमापि ज्योतिस्फाटिकलिङ्गमौलिविरसत्पूर्णेन्दुमान्तामृतैः हस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाक् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमर्चा भासमाना कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्रिजक्षा रुद्राक्षबालाः सुललितवपुषः शाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रगच्छन्तु सौख्यम् कामश्च मे सौमनसश्च मे भद्रञ्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे गन्ता च मे विश्वञ्च मे महश्च मे संविच्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे नगश्च मर्तञ्च मे मृतञ्च मे जीवातश्च मे दीर्घायत्वञ्च मे नमित्रञ्च मे भगिञ्च मे नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषः शिवतमा शिवं बभूवते धनुः शिवाशरव्या यातमतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते शिवाञ्जरित्रताङ्कुरमाहि गुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वविज्जगदयक्ष्मकुं सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहेगश्च सर्वाज्जम्भगं सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्व मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेडनीमहे असौ योपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवागसहस्राक्षाय पीठुषे अथो ये अस्य सत्त्वानोऽहं देभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्तिगोर्ज्याम्
याश्च ते हस्त इषवः पराता भगवो वप निशीर्घ्यशल्यानां मुखा शिवो नः सुमना भव विद्यन्धनः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येष याते हेतिर्मेषुष्टम् विश्वतस्त्वमयक्ष्मजा परिभुजा नमस्ते अस्त्वायुधा जानाततागधृष्णवे हरिते धन्वनो हेतिरस्मान् पृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतगे हरिकेशेभ्यः पशूनां पतगे नमो नमः सस्पिञ्जरागत्पिषीमते विव्याधिनेन्नानां पतगे नमो नमो हरिकेशायोपवीतिने पुष्टानां पतगे नमो नमो रुद्राय तथाविने क्षेत्राणां पतगे नमो नमः सूताय हन्त्याय नमो नमो रोहितागस्थपतगे वृक्षाणां पतगे नमो नमो मन्त्रिणे वाणिजाय नमो नमो भुवन्तगे वार्यवस्कृताय उषधीनां पतगे नमो नम उच्चैर्घोषाय पतये नमो नमः कृत्स्नवीताय धापते सत्त्वनां पतगे नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये निषङ्गिणे एस्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो विघाकुंसद्भ्यो मुष्टतां पतये नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यः नमो नम उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमो नम इषुपद्भ्यो धन्वाभिभ्यश्च प्रतिदधानेभ्यश्च वो नमो नम आगच्छद्भ्यो विसर्गद्भ्यश्च वो नमो नमो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च गानेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च निषादेभ्यश्च वो नमो नम इषकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो स्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाग च रुद्राग च नमः शर्वाग च पशुपतगे च नमो नीलग्रीवाग च शतधन्वने च नमो गिरिशाग च शिपिविष्टाग च नमो मेषुष्टभाग चेषुमते च नमो वामनाग च नमो बृहते च वर्षीकसे च नमो वृद्धाग च अग्रिगाग च प्रथमाग च नम आशवे चाजिराग च नमः शीघ्रिगाग च नम ऊर्व्याग च वस्वन्याग च नमः स्रोतस्याग च द्वीप्याग च नमो ज्येष्ठाग च कनिष्ठाग च नमः पूर्वजाग च परजाग च नमो जघन्याग च बुद्धिगाग च नमः सौभ्याग च प्रतिसर्याग च क्षेम्याग च नम उर्वर्याग च खल्याग च नमः श्लोक्याग च वसान्याग च कक्ष्याग च नमः श्रवाग च प्रतिश्रवाग च नम आशुषेणाग च शुरथाग च चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताग च
नमो दुन्दुभ्याग च हनन्याग च नमो धृष्णवे च प्रवृषाग च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णेषवे च गधिने च नमः स्वागधाग च श्रुत्याग च पथ्याग च नमः काट्याग च नीप्याग च नमः सूद्याग च सरस्याग च नमो वैशन्ताग च नमः कूप्याग च वट्याग च नमो वर्ष्याग च वर्ष्याग च नमो विद्युत्याग च नम ईध्रिगाग च तप्याग च नमो वात्याग च रेष्मिगाग च नमो ॐ नमः सोमाग च रुद्राग च नमस्ताम्राग च रुडाग च नमः शङ्गाग च नम उग्राग च भीमाग च नमो अग्रे वधाग च दूरे वधाग च नमो हन्त्रे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराज नमः शम्भवे च अयस्कराग च नमः शिवाग च शिवतराग च नमस्तीर्थ्याग च कूल्याग च नमः पार्याग च नमः प्रतरणाग चोत्तरणाग च नम आतार्याग च लाद्याग च फेन्याग च नमः सिकत्याग च प्रवाह्याग च नम इरण्याग च प्रपथ्याग च नमः किंशिलाग च क्षगणाग च नमः कपर्दिने च नमस्तल्प्याग च गेह्याग च नमः काट्याग च गह्वरेष्ठाग च नमो निवेश्याग च नमः पागुंसव्याग च रगस्याग च नमः शुष्ट्याग च लोप्याग चोलप्याग च नम ऊर्व्याग च सूर्व्याग च नमः पर्ण्याग च वर्णशुद्याग च नमोपगुरमाणाय चाभिद्धते च नम आख्यदते च प्रख्यदते च नमो वह्किरिकेभ्यो देवानागुम् नमो विजिन्वत्केभ्यो नम आनिरहतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहित येषां पुरुषाणामेषां पशूनां वो येषां किञ्चन ममतत् याते रुद्रशिवा तनोः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमानं मृत्युराय तमसे कपर्दिने यथा नश्यपसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो भयस्कृधिक्षगद्वीराज नमसा विधेवते यच्छञ्चयोश्च मनुरागजे पिता तदश्यामतमरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तो मानो अश्वेषुरीरिषः वीरान् मानो रुद्रभावितो मधीरः विष्पन्तो नमसा विधेवते आरात्ते गोघ्न उत पूरुषघ्ने क्षगद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिकदेव ब्रूह्यथा च नः शर्म गच्छद्विपरः स्तुहि श्रुतं गर्तसदञ्युवानं मृगन्नभीममुपहत्नमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमीढ्वस्तोकागतनजाय मृणजा मेढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसन आचर पिनाकं विकिरितविलोहितरमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रथा बाहुवोस्तव हेतगः तासामीशानो भगवः पराचीना मुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रगो जने वधन्वानि तन्मसि अस्मिन् महत्यर्णवे एन्तरिक्षे भव अधि नीलग्रीवाश्चिति अडुकट्पट नीलग्रीवाश्चितिकण्ठादिमगुं रुद्राडुकट्पट ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतगो विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथि रक्षज ऐलमृदाजव्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रापितस्थिरे येषागुं सहस्रगो जने पथन्वारि तन्मसि
नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे ये दिवि वृषभिषभस्तेभ्यो दशप्राचीर्दश दक्षिणा दशोर्ध्वास्तेभ्यो नमस्ते नो वृणगन्तु ते गं विष्णो द्वेष्टितं वोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सिग ओषधीषु यो रुद्रो भुवना बिभेष तस्मै रुद्राय नमो अस्तु तमुष्टुभिगस्विषुः स्वधन्वाजो विश्वस्य क्षजातिभेषजस्य यक्ष्वा महेशौ मनसाय रुद्रं नमोऽभिर्देववसूनन्दमस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयम् ये ते सहस्रपयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानपगजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो माविशान्तकः तेनान्नेनाप्यागस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो।